संस्कृत पाठशालायां भवतां सर्वेषां समुपस्थितानां स्वागतं कुर्मः। तत्रादौ अस्माकं परिचयः। मम नाम रमाकान्त पाण्डेयः। अहं काशीतः समागतोऽस्मि। काश्यां कश्चन विशिष्टः विश्वविद्यालयः यस्य नाम काशीहिन्दूविश्वविद्यालयः। तस्मिन् विश्वविद्यालये व्याकरणविभागे अहं नियुक्तः सन् व्याकरणम् अध्यापयामि। सम्प्रति अस्यां कक्षायां धातोः व्यापारवाचकत्वे साधकतत्त्वानि विवेचनीयानि इति प्रासङ्गिकः कश्चन विषयः अस्माभिः प्राप्तः। यतोहि अस्माकं वैयाकरणानाम् अयं सिद्धान्तः प्रथममेव अस्माभिः तत्र निरूपितः यत् धातोः फलवाचकत्वं व्यापारवाचकत्वं च स्वीकृतम् अस्माभिः। तत्र व्यापारवाचकत्वे कानि कानि साधकतत्त्वानि सन्ति इत्यत्र विचारः अस्माभिः सर्वैः कर्तव्यः इति धिया तत्र कौण्डभट्टेन तत्र साधकतत्त्वानि प्रस्तूयन्ते। तत्र प्रथमं तैरुक्तं यदि धातोः व्यापारवाचकत्वं नाङ्गीक्रियते तदा किं कार्यं पचनीयञ्च इत्यादि दृष्टं हि कृत्स्वपि किंच क्रियावाचकतां विना धातुत्वमेव न इति भट्टोजीदीक्षितनिर्मितपद्यं कौण्डभट्टः उपस्थापयति। अत्र प्रसङ्गे कौण्डभट्टः निरूपयति, वर्गीकरणं करोति, कानि कानि तत्त्वानि सन्ति, जैः जैः तत्त्वैः तत्र अस्माभिः धातोः व्यापारवाचकत्वम् अङ्गीक्रियते। तत्र प्रथमम् एतानि लक्ष्यानि तैः उपस्थापितानि। केवलं फलमात्रं धात्वर्थः स्वीक्रियते, व्यापारस्य धातुवाच्यत्वं नाङ्गीक्रियते, तदा एतानि लक्ष्यानि सन्ति जैः कौण्डभट्टैः निर्दिष्टानि इमानि लक्ष्यानि, तेषां लक्ष्यानां सिद्धिः न स्यात्। तत्र प्रथमं कौण्डभट्टः वक्ति किं कार्यं पचनीयञ्च इत्यादि दृष्टं हि कृत्स्वपि इति वक्ति। तत्र प्रथमं वक्ति कार्यं, पुनः वक्ति कार्यं पचनीयं। पचनीयं कार्यम् इति लक्ष्यद्वयं सिद्धं न स्यात् यदि धातोः व्यापारवाचकत्वं नाङ्गीक्रियते। पुनश्च वक्ति इत्यादि दृष्टं हि कृत्स्वपि तत्र इत्यादिना अन्यान्यपि लक्ष्यानि तैः सङ्गृह्यन्ते। तत्र तृतीयं लक्ष्यं नखैर्भिन्नः नखभिन्नः हरित्रातः किंच ज्योतिष्ठोऽपि याजी एवं भूतानि लक्ष्यानि सन्ति। येषां सिद्धिः धातोः व्यापारवाचकत्वमन्तरा न भविष्यति। तत्र निरूपणीयम् अस्माभिः कथं न तावत् इमानि लक्ष्यानि सिद्ध्यन्ति। तत्र प्रथमं कार्यम् इति। कार्यम् इत्यत्र क्री धातुः विद्यते, इणत् प्रत्ययः विद्यते। इणत् प्रत्ययस्य विधायकं सूत्रमस्ति रिहलोर्णेत् इति सूत्रम्। तस्य सूत्रस्य अर्थः ऋकारान्ताद्धातोः किंच हलन्ताद्धातोः इणत् प्रत्ययः स्यात्। तस्य प्रत्ययस्य अर्थः कः? यतोहि अयं प्रत्ययः कृत्यसंज्ञकः प्रत्ययः कृत्याधिकारे पठितत्वात्, तस्मात् सर्वेषामपि कृत्यप्रत्ययानां तयोरेव कृत्यक्तखलर्थाः इति दिशा तयोः शब्दस्य अर्थः भावकर्मणोः। तस्मात् सप्त प्रत्ययाः कृत्याः कृत्याः इति सूत्राधिकारे पठिताः सन्ति। सर्वेषामपि सप्त प्रत्ययानां तत्र भावे कर्मणि च तावत् प्रत्ययानाम् उत्पत्तिः भवति। कृतसन्दर्भे इदमपि चिन्तनीयं, यत्र विशेषस्य अर्थस्य निर्देशो न भवति तत्र सामान्यतया सर्वेषां कृतप्रत्ययानाम् उत्पत्तिः कर्तरि भवति अर्थविशेषस्य निर्देशाभावे। किन्तु अर्थविशेषस्य निर्देशे
तत्तत्कृत्संज्ञकाः प्रत्ययाः तत्तदर्थे तावत् भवन्ति धातोः। तत्र इदं प्रस्तावितमस्ति अस्माकं यत् धातोः यः प्रत्ययः आगच्छति, यतोहि धातोः प्रत्ययद्वयं तावत् भवति। एकः प्रत्ययः तिङ् प्रत्ययः, एकश्च प्रत्ययः कृत् प्रत्ययः। तर्हि कृत् प्रत्ययम् आश्रित्य इदानीं धातोः व्यापारवाचकत्वं साधनीयम् अस्ति। अत्र विचार्यं ऋकारान्तात् धातोः हलन्ताच्च धातोः इणत् प्रत्ययः भवति, कस्मिन् अर्थे सिद्ध्यति तयोः भावकर्मणोः इति अर्थे तावत् अयं प्रत्ययः आगच्छति। तत्र क्री धातुः ऋकारान्तो धातुः, एतस्मात् धातोः कर्मणि इणत् प्रत्ययः आगतः। कर्मणि इणत् प्रत्यये कृते सति ऋकारस्य अचोणिति सूत्रेण वृद्धौ कृतायां तत्र कार्यशब्दः कृदन्तशब्दः सिद्ध्यति। तदनन्तरं तस्य प्रातिपदिकत्वे सूत्पत्तौ कार्यमिति रूपं सिद्ध्यति। अत्र प्रासंगिकं विचार्यं धातोः व्यापारवाचकत्वाभावे कथं न इदं लक्ष्यं सिद्ध्यति इति प्रासंगिकमत्र विवेचनीयं यत् उपस्थापयति कौण्डभट्टः। तर्हि कर्मणि प्रत्ययः आगच्छति, तर्हि कर्म इत्यस्य अर्थः कः, कर्मपदार्थः कः, यस्मिन् पदार्थे अयं प्रत्ययः आगच्छति। तर्हि कर्मपदार्थः व्यापारजन्यफलाश्रयत्वरूपः, व्यापारजन्यफलाश्रयत्वरूपः एव कर्मपदार्थः। यतोहि कर्मपदं पारिभाषिकं तस्यार्थोऽपि पारिभाषिकः। यतोहि सिद्धान्तकौमुदीकारः दीक्षितः पारिभाषिकं कर्मपदार्थम् उपस्थापयति। कर्तुरीप्सिततमं कर्मिति सूत्रविचारप्रसङ्गे कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञकं भवति इति तैः निरूपितं। किन्तु तत्र कर्तुः या क्रिया विद्यते, व्यापारः विद्यते, तद्व्यापारप्रयोज्यं यत् फलं विद्यते, तत्फलाश्रयत्वेन इच्छा निरूपिता या उद्देशता, तद् उद्देशताशाली यत् कारकं भवति तत् कारकम् एव कर्म भवति। अत्र कार्यम् इत्यत्र क्री धातोः अर्थः उत्पत्तिः, व्यापारः अर्थः नास्ति। मीमांसकैः उच्यते व्यापारः आख्यातार्थः धात्वर्थः नास्ति, फलमात्रं धात्वर्थः स्वीक्रियते। यदि व्यापारः धात्वर्थः नास्ति तदा क्री धातोः कार्यमित्यत्र केवलम् उत्पत्तिः धात्वर्थः। अत्र व्यापारवाचकं किमपि पदं नास्ति। आख्यातस्थले पचति इत्यादिषु आख्यातं व्यापारवाचकं विद्यते, किन्तु कृदादिस्थले आख्यातबोधकं किमपि पदं नास्ति। तर्हि व्यापारस्य तत्र प्रतीतिरेव न भवति। व्यापारस्य प्रतीतेरभावात् व्यापारजन्यफलाश्रयत्वम् उत्पत्त्याश्रयत्वं तावत् घटादौ, कार्यः घटः इत्यादौ घटादौ अभावात् व्यापारजन्य उत्पत्त्याश्रयः घटः कार्यो घटः इत्यस्य यः बोधः सः बोधः न सेत्स्यति। किंच व्यापारजन्यफलाश्रयत्वरूप उत्पत्तेः आश्रयत्वरूपकर्मणः अभावात् तत्र कर्मणि अयं प्रत्ययः अत्र नागमिष्यति। पारिभाषिकस्य कर्मणः प्रतीतेरभावात् तस्मात् इणत् प्रत्ययस्य अनुत्पत्तौ कार्यमिति रूपं न सेत्स्यति। तस्मात् अवश्यम् अस्माभिः स्वीकर्तव्यं धातोः अर्थः व्यापारः। यदि व्यापारः अर्थः स्वीक्रियते तर्हि क्री धातोः अर्थः उत्पत्त्यनुकूलव्यापारः, उत्पत्त्यनुकूलव्यापारः क्री धातोः अर्थः, इणत् प्रत्ययस्य अर्थः व्यापारजन्यफलाश्रय रूप कर्मपदार्थः। तस्मात् कार्यमित्यस्य अर्थः व्यापारजन्य उत्पत्त्याश्रयीभूतं यत् तत्त्वं तत् कार्यं। तर्हि व्यापारः धात्वर्थः, तेन व्यापारेण जन्या या उत्पत्तिः तदाश्रयीभूतं यज्जत् तत्त्वं तत्सर्वमपि तत्त्वं कार्यपदेन गृहीतं भवति। तस्मात् कार्यम् इति प्रयोगः सिद्ध्यति। प्रकृतिप्रत्यार्थयोः प्रत्यार्थस्य प्राधान्यमिति धिया आश्रयभूतस्य प्रत्यार्थस्य प्राधान्यम् आगच्छति। अन्यथा व्यापारजन्य उत्पत्तेः अभावात् उत्पत्त्याश्रयभूतस्य इणत् प्रत्यार्थस्य असंभवात्
प्रकृतिप्रत्यार्थयोः अनन्वयात् अत्र कार्यम् इत्यस्य रूपस्य सिद्धिः बोधश्च न स्यात् इति तस्मात् अवश्यं व्यापारस्य तत्र धातुवाच्यत्वं स्वीकार्यम् इति प्रथमा युक्तिः कौण्डभट्टेन प्रदत्ता। साधकतत्त्वानि बहूनि सन्ति, तेषु अनेकेषु साधकतत्त्वेषु सत्सु प्रथमं साधकतत्त्वं तत्र कार्यम् इत्यस्य सिद्धिः। पुनः किं कार्यं पचनीयञ्च इति द्वितीयं तत्त्वं कौण्डभट्टः उपस्थापयति भूषणे। पचनीयं पचनीयः ओदनः वक्तव्यः ओदनः इति रूपं न सेत्स्यति। कथं न सेत्स्यति? अत्र पचधातुः तव्यतव्यतनीयरः इति सूत्रेण तव्यत् प्रत्ययः कर्मणि आगच्छति। यतोहि अयं धातुः सकर्मकः, सकर्मकेभ्यः धातुभ्यः तत्र कर्मणि अयं प्रत्ययः आगच्छति। अकर्मकेभ्यः धातुभ्यः तत्र भावे अयं प्रत्ययः आगच्छति। यथा एधितव्यम् एधनीयं त्वया, पक्तव्यं पचनीयञ्च इति रूपं सिद्ध्यति। पचनीयः पक्तव्यः, पक्तव्याः मासाः पचनीयाः मासाः इत्यादि उदाहरणानि तत्र वर्तन्ते। तत्र विचारक्रमे इदं तावत् आगच्छति यत् पचधातुः सकर्मकः, सकर्मकत्वात् एतस्मात् धातोः अनीयर् प्रत्ययः कर्मणि आगच्छति। अत्रापि कर्मपदार्थः प्रकृतधातुपात्तप्रधानीभूत व्यापार प्रयोज्य फलाश्रयत्वरूपः। अत्र प्रकृतधातुपात्तप्रधानीभूतः व्यापारः एव नास्ति। यतोहि मीमांसकानां मते पच धातोः अर्थः केवलं विक्लित्तिः, फलमात्रं धात्वर्थः तैः अङ्गीक्रियते, व्यापारः धात्वर्थः इति न तैः अभ्युपेयते इति रीत्या व्यापारबोधकस्य पदस्य अभावात् व्यापारस्य अप्रतीत्या अत्र प्रकृतधातुपात्तप्रधानीभूतः कश्चन व्यापारः एव नास्ति, येन इदं फलं व्यापारप्रयोज्यं स्यात्, फलाश्रयत्वेन किमपि विवक्षितं स्यात्, येन कर्मपदार्थस्य निर्वचनं स्यात्। यस्मिन् कर्मपदार्थे अयं प्रत्ययः आगच्छेत् तस्मात् कर्मपदार्थस्य अप्रतीत्या कर्मपदार्थस्य असत्वात् अत्र अनीयर् प्रत्ययः न प्राप्तः। अर्थाभावात् प्रकृतिप्रत्यार्थयोः अन्वयः न प्राप्तः, प्रत्ययः अपि न प्राप्तः। तस्मात् पचनीयं पक्तव्यम् इत्यादि प्रयोगाणां लक्ष्याणाम् असिद्धिः इति द्वितीयं तत्त्वं कौण्डभट्टेन धातोः व्यापारवाचकत्वे उपस्थापितम्। एवमेव तैः इत्यादि पदं ग्रन्थे उपात्तं तदपि अत्र विचारणीयं। तत्र आदिना अस्माभिः अङ्गीक्रियते हरिणा त्रातः नखैः भिन्नः। नखैः भिन्नः इत्यत्र कर्णे तावत् तृतीया आगता विद्यते। भिद् धातोः कर्मणि अक्ता प्रत्ययः आगतः। भिद् धातोः अर्थः भेदनं। तर्हि भेदनाश्रयः कश्चन पदार्थः, करणत्वं तावत् भेदनार्थनिरूपितं भवति। कथं? कारकाणां क्रियैव अन्वयः, कारकाणां व्यापारे अन्वयः। तर्हि नख रूपं यत् करणकारकं तस्य कारकस्य व्यापारे अन्वयः प्राप्तः भवति। क्रियानिरूपितं व्यापारनिरूपितं करणत्वं भवति। अत्र व्यापारः एव नास्ति, व्यापारबोधकं किमपि पदमेव नास्ति। मीमांसकैरुच्यते भिदधातोः अर्थः भेदनं, केवलं फलमात्रं धात्वर्थः, व्यापारः अर्थः एव नास्ति। अक्ता प्रत्ययस्य अर्थः तावत् कर्मपदार्थः, अक्ता प्रत्ययस्य भिद्धातो फलमात्रं धात्वर्थः, व्यापारः अर्थः नास्ति कृत्वा व्यापारनिरूपितस्य करणत्वस्य असम्भवात् अत्र करणत्वं न प्राप्तं। करणत्वप्राप्तमन्तरा तृतीया विभक्तिः न प्राप्ता, तृतीयायाः असम्भवात् कर्तुकरणे कृता बहुलम् इति सूत्रेण समासः अपि न भविष्यति। कथं? कर्णे तृतीया यदि आगच्छेत्, करणत्वं यदि किञ्चित् क्रिया निरूपितं स्यात् तदा कर्तुकरणे कृता बहुलं सूत्रेण समासः प्राप्तः स्यात्। अत्र करणत्वं क्रियामन्तरा अनुपपन्नं, तस्मात् अत्र व्यापारबोधकं पदम् अवश्यं स्वीकार्यं। तस्मादेव कारणात् वैयाकरणैः न केवलं फलमात्रं धात्वर्थः अङ्गीक्रियते, व्यापारोऽपि धात्वर्थः तैः स्वीक्रियते। एतावता भिद्धातोऽर्थः तत्र भेदनानुकूलव्यापारः विदारणानुकूलव्यापारः। तर्हि तद्व्यापारनिरूपितं व्यापारजन्यं यत् फलं तस्य फलस्य अत्यन्तं साधकं तावत् कारकं विद्यते नखेति।
तस्मात् तस्य करणत्वं तावत् सिद्धं तस्य कारकाणां व्यापारे भेदनानुकूल व्यापारे भिदधात्वर्थे अन्वयः तत्र अन्वयः सत्वात् समासः प्राप्तः कर्तुकरणे कृताबहुलं सूत्रेण समासश्च सिद्ध्यति। यदि क्रिया अर्थः धातोः अर्थः क्रिया न स्यात् तर्हि कारकाणां क्रियैव अन्वयः इत्यत्र सामर्थ्याभावात् समासस्य प्राप्तिः न स्यात्। येन सह अन्वयः विवक्षितः कारकाणां सः अर्थः एव न प्राप्तः तस्मात् अन्वयः एव न प्राप्तः कथं तत्र समासः इति तृतीयं तत्र साधकतत्वं व्यापारवाचकत्वे तैः उपस्थापितं। किन्तु मीमांसकैः अत्र आक्षेपः क्रियते यत् एवं न तत्र वक्तव्यं कदाचित् आक्षेपादिनापि सामर्थ्यं स्वीक्रियते समासादिषु। यथा अन्येन व्यञ्जनमिति सूत्रं दध्योदनः इत्यत्र गुडधानाः गुडेन धानाः गुडधानाः इत्यत्र समासः तत्र भवति। गुडेन धानाः इत्यत्र कारकबोधकं यद्गुडपदं तस्य अन्वयः धानादि द्रव्ये कथं भविष्यति यतोहि कारकाणां क्रियैव अन्वयः। तस्मात् तत्र क्रियापदं क्रियाबोधकं पदम् अध्याहृत्य गुडेन मिश्रिताः धानाः गुडधानाः इत्यत्र मिश्रणक्रियाद्वारा सामर्थ्यं च आश्रित्य यथा तत्र समासः क्रियते गुडेन मिश्रिताः धानाः गुडधानाः मिश्रणक्रिया करणत्वं तत्र विद्यते अन्येन व्यञ्जनमिति सूत्रारम्भ सामर्थ्यात् तत्र समासः भवति। तथैव अत्रापि नखैर भिन्नः इत्यत्रापि सूत्र समास विधायक सूत्रारम्भ सामर्थ्यात् अत्रापि समासः स्यात्। किमर्थं तावत् समासार्थं तत्र भिदधातुः अर्थः व्यापारः स्वीकर्तव्यः इति आक्षेपः कदाचित् तैः क्रियते तदा तस्य उत्तरम् इदं देयं यत् हरिणा कृतः इत्यत्र अथवा नखैः कृत्वा भिन्नः इत्यत्र हरिणा कृत्वा भिन्नः इत्यत्र अत्रापि कृत्वादिपदम् अध्याहृत्य कथञ्चित् समासः कर्तव्यः तदा यदा साक्षात् अन्वयाभावे तत्र सूत्रस्य चारितार्थ्यं न स्यात्। किन्तु हरिणा कृतः इत्यत्र कर्तुकरणे कृता बहुलम् इति सूत्रस्य चारितार्थ्यं तत्र भवति। तत्र अध्याहारस्य आवश्यकता न तत्र भवति। कथं हरिणा कृतः इत्यत्र क्री धातोः अर्थः कः उत्पत्तिः उत्पत्त्याश्रयः तर्हि उत्पत्त्याश्रये उत्पत्तिद्वारा हरिपदार्थस्य आश्रये अन्वयं कृत्वा उत्पत्तौ साक्षात् अन्वयं विधाय तस्य सामर्थ्यं ज्ञात्वा कर्तुकरणे कृताबहुलं सूत्रस्य चारितार्थ्यं प्राप्तं तत्सूत्रारम्भ सामर्थ्यात् अध्याहारञ्च कृत्वा अध्याहृत्य हरिणा नखैः कृत्वा भिन्नः इत्यत्र समासः सूत्रारम्भ सामर्थ्यात् न कर्तव्यः। तस्मात् अवश्यं नखैः भिन्नः नखभिन्नः हरिणा त्रातः हरित्रातः इत्यत्र समासं बोधयितुं समासविधानार्थम् अवश्यं तत्र व्यापारस्य धातुवाचकत्वं धातोः व्यापारवाचकत्वं व्यापारस्य धातुवाच्यत्वम् अवश्यं स्वीकर्तव्यं। विशेषतः इदमपि ज्ञेयं यत् नखैः भिन्नः हरिणा त्रातः इत्यत्र यः शाब्दबोधः भवति व्यापारजन्य यः भेदनाश्रयः सः नख साधनेन जन्यः नख साध्यः एवं भूतः यः अर्थः उत्पद्यते सः अर्थः शाब्दबोधः कथं भविष्यति। नख करणक व्यापारजन्य भेदनाश्रयः नख भिन्नः इत्यस्य यः अर्थः सः अर्थः कथमागमिष्यति। मध्ये शाब्दबोधे व्यापारः प्रतीयमानो भवति। व्यापारवाचकः कश्चन धातुरेव नास्ति कश्चन शब्दः एव नास्ति तर्हि एतावान् बोधः न भविष्यति। अतः अवश्यं तत्र धातूनां व्यापारवाचकत्वं स्वीकार्यं। किंच यथा नखैः भिन्नः इत्यत्र समासः न प्राप्तः तथैव हरिणा त्रातः इत्यत्र हरि इत्यत्र त्रयिङ् धातोः रक्षणे त्रयिङ् रक्षणे इति धातोः अक्ता प्रत्यये कर्मणि कृते सति कर्तुः अनुक्तत्वात् तृतीया। हरिणा त्रातः इत्यत्र कर्तुकरणे कृताबहुलं सूत्रेण समासः कर्तव्यः किन्तु हरिपदार्थे कर्तृत्वमेव नागमिष्यति। कर्तृत्वबोधकता तत्र नागमिष्यति। कर्तृत्वन्नां व्यापाराश्रयत्वं प्रकृतधातु उपात्त प्रधानीभूत व्यापाराश्रयत्वं कर्तृत्वम्
अत्र प्रकृतधातुः त्राधातुः तद्धातुः उपस्थाप्य प्रधानीभूतः कश्चन व्यापारः नास्ति येन व्यापाराश्रयत्वेन हर्यादौ कर्तृत्वं सिद्ध्येत। अतः हर्यादौ कर्तृत्वाभावात् नखादौ करणत्वाभावात् अत्र कर्तृत्वकरणत्वयोरभावात् कर्तुकरणे कृता बहुलं सूत्रेण समासः न प्राप्तः। तदा अवश्यं तत्र धातोः व्यापारवाचकत्वं स्वीकार्यम् इति चतुर्थं तावत् तत्त्वं कौण्डभट्टेन उपस्थापितं। प्रथमं तत्त्वं कार्यं, द्वितीयं तत्त्वं पचनीयं, तृतीयं तत्त्वं नखैर्भिन्नः नखभिन्नः, चतुर्थं तत्त्वं तावत् हरिणात्रातः हरित्रातः इति पंचमं तत्त्वं तैः उपस्थाप्यते। यदि धातोः व्यापारवाचकत्वं नाभ्युपेयते तदा ज्योतिष्टोम याजी इति प्रयोगस्य सिद्धिः न स्यात्। ज्योतिष्टोम याजी इति प्रयोगः कथं सिद्ध्यति? अत्र भूतेत् सूत्रस्य अधिकारः कर्णे यजः इति सूत्रे गच्छति। भूताधिकारे कर्णे यजः इति सूत्रं विद्यते। कर्णबोधकं सुबन्तम् उपपदं चेत् तदा यज धातोः भूते कर्तरि इणिनि प्रत्ययः भवति इति तस्य सूत्रस्य अर्थः। इणिनि प्रत्ययः भूते कर्तरि भवति, यज धातुः भवति, कर्णे उपपदे भवति। ज्योतिष्टोमेन इष्टवान् इति ज्योतिष्टोम याजी, ज्योतिष्टोम कर्णक भूतकालिक यागकर्ता इति ज्योतिष्टोम याजी इत्यस्य बोधः। अत्र विचारः कर्तव्यः यत् ज्योतिष्टोम याजी इत्यत्र यज धातोः अर्थः केवलं फलमस्ति, व्यापारः एव नास्ति। यदि व्यापारः न विद्यते तर्हि व्यापाराश्रयस्य प्रधानीभूत व्यापाराश्रयस्य कर्तृत्वस्य अभावात् कर्तरि इणिनि प्रत्ययः नागमिष्यति। प्रथमं कर्तृत्वं तावत् सुस्पष्टं स्यात्, कर्तृत्वस्य सिद्धिः स्यात्, तदनन्तरं तस्मिन् अर्थे अयं प्रत्ययः उत्पद्येत्। किन्तु अत्र कर्तृत्वं तावत् सिद्धमेव नास्ति। यतोहि मया पूर्वम् उक्तं किन्नाम कर्तृत्वम् इत्युक्ते प्रकृतधातुपात्रप्रधानीभूत व्यापाराश्रयत्वं कर्तृत्वं, प्रकृतधातुः यजधातुः, तद्धातुपात्रप्रधानीभूतः व्यापारः न विद्यते, येन व्यापाराश्रयत्वरूपं कर्तृत्वं सिद्ध्येत। अतः कर्तृत्वसिद्ध्यमन्तरा कर्तृत्वस्य कर्तृत्वभूतस्य अर्थस्य अप्रसिद्धत्वात् तत्र कर्णे यजः इति सूत्रेण कर्तरि इणिनि प्रत्ययः नागमिष्यति। तस्मात् ज्योतिष्टोम याजी इत्यस्यापि प्रयोगस्य सिद्धिः न भविष्यति। तस्मात् अवश्यं तत्र एतस्मिन् क्रमे धातोः व्यापारवाचकत्वं स्वीकार्यं, केवलं फलमात्रं धात्वर्थः नाङ्गीकर्तव्यः इति अस्माकं सिद्धान्तः आगतः। किंच पंचसु तत्वेषु साधकतत्वेषु उपस्थापितेषु सत्सु पुनः कौण्डभट्टः विशिष्टं तत्त्वम् उपस्थापयति। किं कार्यं पचनीयञ्च इत्यादि दृष्टं हि कृत्स्वपि किंच क्रियावाचकतां विना धातुत्वमेव न इति द्वितीयेन वाक्येन किमप्यपूर्वं तावदुपस्थापयितुम् उपक्रमते। यदि व्यापारस्य धातुवाच्यत्वं नाभ्युपेयते तदा भूप्रभृतीनां धातुत्वमेव न स्यात्, धातुसंज्ञैव न स्यात्। यतोहि धातुसंज्ञा विधायकं सूत्रं किमस्ति, येन भूप्रभृतीनां धातुसंज्ञा विधीयते, तच्च सूत्रं भूवादयो धातवः। एतस्य विवरणम् अवश्यं करणीयं, येन इदं सिद्धं स्यात् यत् कथं क्रियावाचकत्वं विना धातुत्वसिद्धिः न भविष्यति। एतस्मिन् धातुसंज्ञा विधायके सूत्रे धातुसंज्ञा विधायक सूत्रार्थान्तरगते क्रियायाः प्रवेशः कथं भवति इति विचारः कर्तव्यः। यदा विचारः अस्माभिः क्रियते तदा इदम् आगच्छति। भूवादयो धातवः इति सूत्रम्। अत्र भूवादयः इत्यत्र भूवा इत्यनयोः शब्दयोः परस्परं तावत् द्वन्द्वसमासः। भूश्च वाश्च इति भूवौ इति प्रथमं द्वन्द्वसमासश्च क्रियते। पुनः आदिश्च आदि इति स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रेण
शब्दगत सारूप्यस्य सत्वात् तत्र एकशेषः क्रियते। भूवा पदयोः द्वन्द्वसमासः क्रियते। द्वन्द्वसमास एकशेषानन्तरं पुनः बहुव्रीहि समासः क्रियते। भुवौ आदिर्जेषां ते भूवादयः इति एतस्य भूवादयः इति पदस्य तावत् समासः भवति। किन्तु समासेन नागच्छति लक्षणकुक्षौ क्रियावाचकत्वं, येन क्रियावाचकत्वं विना धातुत्व सिद्धिरेव न स्यात्, यथा कौण्डभट्टेन प्रोक्तं। किन्तु समासस्य यदा व्याख्यानं क्रियते, विवरणं क्रियते, तदा अवश्यं लक्षणकुक्षौ इदम् आगच्छति। कथं? प्रथमं तत्र विचारणीयं धातुसंज्ञाविधायके सूत्रे यत् द्वन्द्वसमासः कस्यां परिस्थितौ भवति। द्वन्द्वसमासस्य परिस्थितिः का विद्यते? द्वन्द्वसमासः इतरेतरयोगद्वन्द्वः, समाहारद्वन्द्वः, समुच्चयः, अन्वाचयः इति चत्वारः चार्थाः भवन्ति। चतुर्षु चार्थेषु चार्थद्वये तावद् द्वन्द्वसमासः भवति। समुच्चय अन्वाचय रूप चार्थे द्वन्द्वसमासः न भवति, सामर्थ्याभावात्। तत्र सामर्थ्यं नास्ति। तत्र द्वन्द्वस्थलीयं सामर्थ्यं किमस्ति? द्वन्द्वस्थलीयं सामर्थ्यं अन्यसमासस्थलीय सामर्थ्याद् भिन्नं सामर्थ्यं स्वीकृतं भवति। द्वन्द्वस्थले जयोः पदार्थयोः द्वन्द्वः चिकीर्षितः, तद्वयस्य समुदितस्य तद्वयस्य पदार्थस्य एकस्यां क्रियायाम् एकस्मिन् पदार्थे वा केनचित् एकेन संसर्गेण अन्वयः यदा भवति, तस्यामेव परिस्थितौ द्वन्द्वसमासः क्रियते। तत्र द्वन्द्वघटक समुदितानां पदार्थानाम् एकपदार्थान्वयित्वरूपं संश्लिष्टम् एव सामर्थ्यं तावदत्र विवक्षितम्। अतएव भगवान् भाष्यकारः समर्थः पदविधिः इत्यस्मिन् सूत्रे समर्थपदस्य विवरणावसरे तैः एकार्थीभावपक्षम् आश्रित्य तत्र संश्लिष्टः संबद्धः, संश्लिष्टः अर्थः समर्थः, संबद्धः अर्थः समर्थः इति विवरणद्वयं। तत्र एकार्थीभावपक्षे संश्लिष्टः अर्थः, संश्लेषः अनेक रूपेण भवति। संबद्धः अर्थः समर्थः इति विपेक्षावादिनां मते, संश्लिष्टो अर्थः समर्थः इति एकार्थीभाववादिनां मते। तत्र एकार्थीभाववादिनां मते संश्लेषः संश्लेषोपायः अनेकविधः। यथा राजपुरुषः इत्यत्र संश्लेषः भवति, न हि पुरुषात् राजपदार्थः भिन्नः, न हि राजपदार्थात् पुरुषपदार्थः भिन्नः, अत्यन्तं परस्परं संश्लिष्टः संश्लेषेण तत्र राजपुरुषत्वावच्छेदेन राजपुरुषस्य तत्र विशिष्टा उपस्थितिः तत्र भवति। न हि राजात्वेन न हि पुरुषत्वेन अपि तु राजपुरुषत्वेन या राजपुरुषस्य संश्लिष्टा अत्यन्तं श्लिष्टा या उपस्थितिः भवति, तत् उपस्थितिविषयीभूतो यः अर्थः स एव अर्थः संश्लिष्टः समर्थः स एव एकार्थीभावः। तथैव द्वन्द्वसमासेपि एकस्मिन् पदार्थे जयोः पदार्थयोः द्वन्द्वः विवक्षितः, तयोः पदार्थयोः एकस्मिन् पदार्थे एकेनैव संसर्गेण अत्यन्तं संश्लेषः इष्टः। यदि एकस्मिन् पदार्थे समस्मान् पदार्थानाम् अत्यन्तं श्लेषः संश्लेषः, तदा तत्र द्वन्द्वस्थलीयं तत्र एकार्थीभावः भवति। तादृशम् एकार्थीभावं स्वीकृत्य द्वन्द्वसमासः क्रियते। अत्र किंच क्रियावाचकत्वं विना धातुत्वमेव न इति पंक्तिविचारे द्वन्द्वसमासः प्रथमदृष्ट्या न प्राप्तः। यतो हि भूशब्दस्य अभेदसम्बन्धेन व्यवस्थार्थक आदौ अन्वयः, वाशब्दस्य स्वनिष्ठप्रतियोगितानिरूपकत्वसम्बन्धेन प्रकारार्थक सादृश्यार्थक आदौ अन्वयः, भिन्न भिन्न संसर्गेण भिन्न भिन्न पदार्थे संश्लेषस्य सत्वात् अत्र एक पदार्थान्वयित्व रूप सामर्थ्यं द्वन्द्वस्थलीयं यच्च विवक्षितं तत् सामर्थ्यं नास्ति। तादृशस्य सामर्थ्यस्य अभावात् अत्र द्वन्द्वः न प्राप्तः इति प्रथमं तावद् विचारः कृतो विद्यते। तत्र विचारप्रसङ्गे पुनः तत्र विचारणीयं भवति यत् क्वचित् सामान्यज्ञानमपि लक्ष्यसाधकं सूत्रप्रयोजकं भवति। यथा आद्यन्तौ टकितौ इति सूत्रस्य उदाहरणं दत्तं। तत्र आदिश्च अन्तस्य आद्यन्तौ टश्च कश्च टकौ
टकौ इतौ ययोस्तौ टकितौ इति विचार प्रसंगे आद्यन्तौ इति द्वितीय इति प्रथमान्तार्थस्य पदार्थस्य टकितौ इति प्रथमान्तार्थ पदार्थेन सह प्रथमं सामान्यतया अभेदान्वयं स्वीकृत्य पश्चात् विशेषार्थ निरूपणं पश्चात् क्रियते इति। अतः सामान्यमपि ज्ञानं सामान्यमपि तत्र अन्वय तत्वं तत्तद् सूत्र प्रवृत्ति प्रयोजकं भवति। तथैव प्रकृत प्रसंगेपि भुवौ इत्यस्य आदि इत्यत्र अन्वयः कर्तव्यः, समुदायस्य समुदाये अन्वयः कर्तव्यः। अन्वय नियामकः संसर्गः स्वघटकाभिन्न घटितत्वं स्वघटकाभिन्न घटितत्वं स्वघटकनिष्ठ प्रतियोगिता निरूपक सादृश्यवत् घटितत्वम् इति संबंधद्वयेन तत्र समुदायस्य भुवौ इत्याकारकस्य समुदायस्य समुदितस्य भुवा पदार्थस्य समुदिते आदि पदार्थे तत्र अन्वयः भवति। तादृशम् एकक्रियान्वयित्वम् एक पदार्थान्वयित्व रूपं सामर्थ्यमपि आगतं। समन्वयः तावत् संक्षेपेण सर्वैः कर्तव्यः। इदानीं ध्यानं देयं यत् स्वं भुवौ इति तद्घटकः भू इति तदभिन्नः आदि इति तद्घटितत्वं समुदिते आदौ गच्छति। पुनश्च द्वितीयः संसर्गः स्वं भुवौ इति तद्घटकः वा इति तन्निष्ठ प्रतियोगिता निरूपक सादृश्यवत् आदि इति तद्घटितत्वं समुदिते आदौ इति। एवं कृत्वा स्वभिन्ना घटितत्व स्वघटकाभिन्ना घटितत्व स्वघटकनिष्ठ प्रतियोगिता निरूपक सादृश्यवत् घटितत्व एतद् उभय संसर्गेण समुदितस्य भूवा पदार्थस्य समुदिते आदि पदार्थे एक पदार्थान्वयित्व रूपं सामर्थ्यम् उररीकृत्य अत्र समासः संसाध्यते। समासानन्तरं तत्र सादृश्यं केनोपायेन गृहीतव्यं। प्रायः सादृश्यं सर्वत्र सादृश्य प्रतियोगी यः भवति तत्र प्रतियोगिनी यः अवच्छेदकतया प्रविष्टो धर्मः तद्धर्म व्यापकत्वेन व्यापकधर्मेण तावत् सादृश्यं गृहीतं भवति। अत्र दीक्षितेन क्रियावाचकत्वेन सादृश्यं वा इत्यस्य सादृश्यं भू इत्यत्र क्रियावाचकत्वेन सादृश्यं गृहीतं। तस्मात् क्रियावाचकत्वे सति भवादिगणपठितानुपूर्वी सदृशानुपूर्वी यत् तत्त्वं तद्धातुत्वम् इति लक्षणं तैः निर्दिष्टम्। धातु संज्ञा विधायक सूत्रस्य अर्थः तैः कृतः। एतस्मिन् लक्षणे एतस्मिन् अर्थे क्रियावाचकत्वस्य प्रवेशः आगतः। यद्यपि क्रियावाचकत्व प्रवेशे अन्यः अपि विचारः अवशिष्टः। कथं सादृश्य प्रतियोगी वा इति प्रतियोगिता वकारनिष्ठा प्रतियोगितावच्छेदकी भूतो धर्मः वात्वं तदपेक्षया क्रियावाचकत्वं व्यापकम् अस्ति न वा इत्यपि विचारः कर्तव्यः। क्यों सादृश्य प्रतियोगितावच्छेदक व्यापकीभूत धर्मेण सादृश्यं गृहीतं भवति। यथा चंद्रः इव मुखं तर्हि प्रतियोगी चंद्रः प्रतियोगितावच्छेदक चंद्रत्वं तदपेक्षया आह्लादकत्वम् आह्लादजनकत्वं वा व्यापकीभूतो धर्मः तद्धर्मेण सादृश्यं तत्र यथा गृहीतं भवति तथा अत्र अस्ति न वा इति विचारः कर्तव्यः। तर्हि वात्वं विकल्पार्थक वा धातौ विद्यते। विकल्पार्थक वा धातुः अस्ति। विकल्पार्थक वा शब्दः अव्ययसंज्ञकः शब्दः तत्र वात्वं विद्यते। किन्तु सः अव्ययबोधकः शब्दः न हि क्रियां वक्ति। तस्मात् तत्र क्रियावाचकत्वाभावात् तत्र सादृश्य प्रतियोगितावच्छेदक व्यापकीभूतत्वं क्रियावाचकत्वं नास्ति। तत्र क्रियावाचकत्वं कुतः नास्ति कथं नास्ति यतो हि अत्र क्रियावाचकत्वे वाचकत्व घटक क्रियापदेन तत्र साध्यक्रिया गृहीता भवति। साध्यक्रियावाचकत्वम् अपेक्षितं। सामान्यतया सत्वभूता क्रिया विकल्पार्थके वा शब्देपि विद्यते। यः विकल्पार्थकः वा शब्दः सः सत्वभूतां क्रियाम् उपस्थापयति। विकल्पः काचित् क्रिया विद्यते किन्तु क्रियान्तरस्य आकांक्षा सत्वेन तत्र असत्वभूतत्वं नास्ति। असत्वभूतक्रियावाचकत्वमेव धातुपदेन गृहीतं भवति। अतः क्रियावाचकत्वेन सादृश्यं
गृहीतुमशक्यं व्यभिचारात्। तस्मात् सादृश्यपदेन साहचर्यस्य ग्रहणं करणीयं भवति। सादृश्यञ्च क्रियावाचकत्वेन इत्यस्य तात्पर्यमस्ति अस्माकं साहचर्येण क्रियावाचकत्वं गृहीतव्यं भवति। साहचर्यं कथं ग्रहणीयं? तत्र वा शब्दस्य साहचर्यं गृहीतव्यं। भू इत्यत्र वकारो द्विविधः, अव्ययसंज्ञकः, धातुश्च। उभावपि तत्र क्रियावाचकत्वं तिष्ठति। उभयोः क्रियावाचकत्वं विद्यते। तत्साहचर्यात् भूशब्दोऽपि द्विविधः, भूविवाचकः, सत्तावाची च भूशब्दः। तत्साहचर्यात् क्रियावाची भूशब्दः गृहीतः भवति। स च भूशब्दः असत्त्वभूतक्रियावाची, तत्साहचर्यात् वा शब्देपि असत्त्वभूतक्रियावाची वा शब्दः गृहीतव्यः। तर्हि परस्पर साहचर्येण असत्त्वभूतक्रियावाचित्वम्, असत्त्वभूतभूशब्दः क्रियावाची, तत्साहचर्यात् क्रियावाचित्वम्, उभयोः साहचर्यात् क्रियावाचित्वं तावत् गृहीतं भवति। तस्मात् लक्षणकुक्षौ इदमागच्छति क्रियावाचकत्वे सति भवादिगणे पठितत्वं। तर्हि भूप्रभृतीनां यदि व्यापारवाचकत्वं न स्यात्, केवल फलवाचकत्वं स्यात्, तर्हि धातुसंज्ञा कथं सेत्स्यति? अतः किंच क्रियावाचकत्वं विना धातुत्वमेव न इति व्यवहारः नागमिष्यति। यदि मीमांसकैः एवम् उच्येत, क्रियते या सा क्रिया एवं लक्षणं क्रियते, क्रिया शब्दस्य अर्थः क्वचित् फलेपि प्रसिद्धः, तर्हि भूशब्दः यदि फलवाची, फलमपि क्रिया, तर्हि क्रियावाचकत्वम् अस्त्येव। क्रियावाचकत्वं विना धातुत्वमेव न इति ग्रन्थस्य संगतिः कथं भविष्यति इति विचारः कर्तव्यः। यतोहि कर्तिकर्मव्यतिहारे इत्यस्मिन् सूत्रे क्रियापदस्य व्यवहारः फले तावत् दृष्टः विद्यते। तो क्रियापदस्य व्यवहारः फलेपि प्राप्यते, क्रियापदस्य व्यवहारः व्यापारे भी प्राप्यते। यदि क्रियापदस्य व्यवहारः फले प्राप्यते तर्हि फलवाचकत्वेनापि क्रियावाचकत्वम् आगच्छति। तस्मात् सर्वेषां भूप्रभृतीनां क्रियावाचकत्वेन फलवाचकत्वेन धातुत्वं सेत्स्यति एव। किमर्थं क्रियावाचकत्वं विना धातुत्वमेव न इति ग्रन्थस्य अभिप्रायः कः भविष्यति इति विचारः क्रियते। तत्र क्रियाशब्दः द्वेधा वर्तते इति। एकः यौगिकः, एकश्च रूढः। व्यापाररूपे अर्थे क्रियापदं रूढम् अस्ति। यदि व्यापाररूपे अर्थे क्रियापदं रूढं, फलरूपे अर्थे क्रियापदं च यौगिकं, क्रियते या सा क्रिया इति व्युत्पत्त्या क्रियते उत्पाद्यते यत् तत् क्रिया इति एवं भूते अर्थे स्वीकृते क्रियापदस्य अर्थः भवति फलम्। अयं यौगिकः अर्थः। एवं क्रमेण तत्र अनेकानि साधकतत्त्वानि मया उपस्थापितानि। प्रस्तावनायां पूर्वमेव एतत् निर्दिष्टमासीत् यत् अयं विषयः अस्माभिः गृहीतव्यः, व्याख्येयः। तदनुसारं तावद् व्याख्या च अस्माभिः कृता। किञ्च अग्रे सकर्मकत्व अकर्मकत्व व्यवस्थायाः अपि सिद्धसाध्य व्यवस्थापि तत्र उच्छिन्ना भविष्यति यदि धातोः व्यापारवाचकत्वं नाङ्गीक्रियते। यतोहि व्यापारम् आश्रित्य साध्यव्यवस्था, व्यापारम् आश्रित्य सिद्धव्यवस्था च प्रचलति। अतएव अग्रे तत्र उक्तं विद्यते आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता। तर्हि आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता, तर्हि आख्यातपदेन आख्यातशब्देन किं गृहीतव्यं? तत्रापि तत्र पारिभाषिकः विचारः अस्ति। आख्याते शब्दौ यत्र इति आख्यातशब्दः तस्मिन् आख्यातशब्दे, तर्हि आख्यातः आख्याते शब्दौ यस्मिन्, तर्हि आख्यातद्वय घटितं वाक्यं गृहीतव्यम् आख्यातशब्देन। यदि केवलम् एकाख्यात घटितं वाक्यम् अभिप्रेतं स्यात् तर्हि आख्यातशब्दे इत्यत्र कर्मधारय समासः स्यात्। आख्याते शब्दौ यस्मिन् एवं भूतः बहुव्रीहि समासः न स्यात्। कर्मधारय समासे कृते सति आख्यात कथने नैव बोधः स्यात् शब्दग्रहणस्य यत् स्वारस्यं
तत्स्वारस्यं तत्र विनष्टं स्यात्। अतः अवश्यं तत्र आख्यात शब्दे तत्र बहुव्रीहि समासः स्वीकर्तव्यः शब्दग्रहणबलात्। एवञ्च तत्र आख्यातद्वये घटितं वाक्यं तावत् स्वीकर्तव्यं, तच्च वाक्यं पस्समृगो धावति। पस्समृगो धावति इत्यत्र सिद्धसाधनव्यवस्था विद्यते। तर्हि सिद्धसाधनव्यवस्थापि तत्र व्यापारमन्त्रा न सिद्ध्यति, सिद्धसाध्यव्यवस्थापि व्यापारमन्त्रा न तिष्ठति। अतः अवश्यं धातोः व्यापारवाचकत्वं स्वीकर्तव्यं, येन धातूनां सिद्धत्वव्यवहारः, साध्यत्वव्यवहारः, सिद्धसाधनव्यवस्था, सकर्मकत्व अकर्मकत्वव्यवस्था एवञ्च धातूनां परस्परं पर्यायत्वम् इत्यादि न सिद्धेत। लक्ष्याणां सिद्धि यथा स्यात् तदर्थं तत्र अवश्यं तत्र व्यापारस्य धातु वाच्यत्वं स्वीकार्यम् इति रीत्या तत्र समग्रं विषयं संस्थाप्य इदानीम् उपस्थितान् सर्वान् धन्यवादं वितरामि। धन्यवादाः।